ओम शुभनिधौ अस्या श्री देवाभयसन्निधौ श्री विश्वावसुरावसंवत्सरे उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासस्तु महापौर्णमी तिथेः वासरावासरस्तु गुरुवासरे शुभवासरे एवं विशेषण निमित्तायां शुभदिनौ अस्याः गोत्रो भवस्याः नानागोत्राणामभिधानाः अन्तसगोत्रोस्य राधाक्षराणां सायुधसनोषाय गणेशनामस्त्रावणधर्मिणा आयुहारोग्येश्वर्याकृतो श्रीमहादेवी अमृतासिद्धर्थं यः यागाख्यं धर्मदर्शे सहकुटुम्बानां गर्भोत्तवस्य रघुमानां गुणातनं सुप्रिया शिवनामस्य देवी कर्णात् अक्षन्तलगोत्तवस्य भगवतयानञ्जलिसायकमोदकस्याः उषाग्रनामस्य विवेकानन्दपद्माद शीतल गौरवनामस्य श्रद्धानिकाशी श्रीकरनामस्य सह कुटुम्बानां देवी कर्णागदासिद्धर्थं सह कुटुम्बानां पैडिपालगोत्रोमस्य रणकाल पैडिराजुनागमने लोहितराजनामस्य रेवती नक्षत्रस्य पुत्रकस्य अम्मवार कर्णागरस्य आरोग्यप्राप्तस्तु अष्टैश्वर्यास्तु देवी अनुग्रहसिद्धिरस्तु असुरगोत्रोमस्य कोण्डसीमासु वरजानामस्य गोपका वैभवे गोपान धातुजयः अस्य नामधेयस्य गुण्ड विजयलक्ष्मी आरोग्यप्राप्तस्तु अम्मवारि अनुग्रहयोगप्राप्तस्तु तथास्तु महायागाख्यं करिष्ये कालकैगोत्रोस्य पेशर संतोष रजतानामस्य रुबान् श्रीनामधेयस्य रुबांशी जन्मदिनोत्सवान् जनामवासिनो महायागाख्य दुर्गा यागाख्यं करिष्ये जयऋषिगोत्रोस्य बुद्ध सत्यनारायण शिवकुमारस्य उदयदिव्यायासस्य आदेशुमा प्रज्ञाकुमार सत्यनारायण आरोग्य प्राप्तस्तु श्री अम्मवार गणेश महायागाख्यं धर्म करिष्ये कालकैगोत्रोस्य पेशर संतोषितान् सदिवां श्रीनामधेयस्य अम्मवार गणेशस्तु आरोग्य अष्टैषु देवा यागाख्यं पौर्णम यागाख्यं करिष्ये पसलगोत्रोस्य दत्तशीलनामधेयस्य अमावासंलो पौर्णमी संदर्भेन महायागाख्यं अम्मवारनुग्रहसिद्धिरस्तु तथास्तु नानागोत्राभ्यां गोत्रोभवस्याः गोल्ललपल्लि मल्लన్న गोल्लल मल्लल गोत्रोभवस्य రాజశేఖరనామధేయस्य కృష్ణవేణనామధేయस्य పిల్లల పేర్లు చెప్పు लिंगनामधेयस्य लक्ष्मीनामधेयस्य वेंकटेशनामधेयस्य कल्याणनामधेयस्य सुरेशनामधेयस्य अक्षयनामधेयस्य वैश्वसहस्रनामधेयस्य कुटुंबानां अंदर वच्चिनट्टुगा ओके सह कुटुंबानां गोत्रोभवस्य अक्षंतरा गोत्रोभवस्य संपत्नामधेयस्य स्वरूपानामधेयस्य यशींद्रनामधेयस्य मनोजनामधेयस्य सह कुटुंबानां अंदरू కూడా అమ్మ మీ గోత్రము మీ పేరు పిల్లల పేరు మనసులో సంకల్పం చేసుకోండి కాళీ జై కాళీ జై చండీ జై శక్తి జై భవానీ జై భవానీ జై భవానీ జై దుర్గా భవానీ మాతా की జై నంది మాతా की ఆదిపర శక్తి భువనేశ్వరి మాతా की జై దుర్గా जय दुर्गा जय दुर्गा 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 जय दुर्गा जय माता जय माता जय काली जय काली जय दुर्गा भवानी माता की जय दुर्गा भवानी